इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका लता। आदौ मुख्य वार्ताः। महाराष्ट्रस्य नवनिर्वाचितेन मुख्यमन्त्रिणा देवेन्द्र फडणवीसेन स्वपदात्यागपत्रं प्रदत्तम्। राज्यसभायामद्य ऐषमः ट्रांसजेंडर संरक्षणाधिकार विषयकं विधेयकम् अभ्युपगतम्। भारतीयान्तरिक्षानुसन्धान संघटनम् अर्थ ऑब्जर्वेशन इति धरावलोकनाख्यम् उपग्रहं कार्टोसेट तृतीयं श्वः प्रक्षेपयिष्यति। देशः अद्य परिपाल्यते 70वां संविधान दिवसः। अपि च पाकिस्तानस्य उच्चतमन्यायालयेन तत्सैन्य प्रमुखस्य कमर जावेद बाजवायाः कार्यकालं नैव अग्रेसारयिष्यते इति निर्णयः प्रदत्तः। महाराष्ट्रस्य नवनिर्वाचितेन मुख्यमन्त्रिणा देवेन्द्र फडणवीसेन स्वपदात्यागपत्रं प्रदत्तम्। अमुना अद्य सायं राज्यपालाय भगतसिंह कोश्यारी वर्याय प्रदत्तं निजत्यागपत्रम्। मुम्बईनगरे वार्ताभिकरणैः सार्धं संवादक्रमे फडणवीसः प्रत्यपादयत् यत् एनसीपी दलनेतुः अजीत पवारस्य उपमुख्यमन्त्रिपदात् त्यागपत्र प्रदानात् परं तदीय प्रशासनं बहुमत परीक्षणे नैव साफल्यम् अवाप्स्यति। अमुनोक्तं यत् भाजपा दलं विपक्षिभूमिकायाः उत्तरदायित्वं सर्वात्मना निभालयिष्यति। इतः पूर्व शीर्षन्यायालयेन महाराष्ट्र विधानसभायां बहुमतं प्रस्तोतुं दलद्वयं समादिष्टमासीत्। ध्येयमस्ति यत् शिवसेना एनसीपी कांग्रेस दलानां संयुत्या शीर्षन्यायालये एका याचिका प्रस्तुतासीत् यस्याम् उल्लेखः अवर्तत यत् अल्पविधायक परिसंख्यातं भाजपादलं प्रशासन विरचनाय नैव समार्हम्। अतः शिवसेना संयुतिदलाय प्रशासन रचनार्थं राज्यपालः समामन्त्रयेत्। इदमेव प्रकरणमभिलक्ष्य अद्य उच्चतमन्यायालये वादश्रवणं समाचरति स्म। राज्यसभायामद्य ऐषमः ट्रांसजेंडर इति क्लीबानां संरक्षणाधिकार विषयकं विधेयकम् अभ्युपगतम्। लोकसभायाः कार्यजातमपि द्विवादनं यावत् समारब्धम्। इसरो इति भारतीय अंतरिक्ष अनुसंधान संघटनम् अर्थ ऑब्जर्वेशन इति धरावलोकनाख्यम् उपग्रहं कार्टोसेट तृतीयम् इति श्वः प्रक्षेपयिष्यति। देशे अद्य परिपाल्यते संविधान दिवसः। नवम्बर मासस्य 26 दिनांके एव 49-29 शततमे वर्षे संविधानसभया संविधानमिदं अंगीकृतम् आसीत्। तदनु 50-29 शततमे वर्षे नवम्बर 26 तिथौ संविधानस्य प्रावधानानि पूर्णतोदृशा प्रभावम् आपन्नानि। एतद्धि आसीत् नूतनस्य भारतीय जनतान्त्रिकैतिहासस्य प्रारम्भः। ऐषमः संविधान दिवसस्य विशिष्टे 70वर्षपूर्त्यवसरे संसदः केन्द्रीयकक्षे समाकारितं संयुक्तसत्रम्। संयुक्ताधिवेशनं सम्बोधयता राष्ट्रपतिना रामनाथकोविन्देन अधिकारकर्तव्यञ्च अन्योन्याश्रितत्वेन उदीरितम्। प्रोक्तम् अधिकार विषयः चिन्तयद्भिः नागरिकैः तत्कर्तव्य विषयोऽपि विचारणीयः। अत्रावसरे सम्भाषमाणः उपराष्ट्रपतिः एम् वेंकैया नायडुः प्रावोचत् यत् विगतेषु 70 वर्षेषु लोकः लोकतान्त्रिक संविधानस्य संवर्धनेन सहैव एतत् सशक्तिकरणार्थमपि प्रयासरतं विद्यते। प्रधानमन्त्रिणा नरेन्द्र मोदिनापि संयुक्ताधिवेशनं सम्बोधयता संविधानस्य समग्रतायाः शक्तिश्च उल्लेखो विहित। लोकसभाध्यक्षेण ओम बिरला वर्येण देशस्य विकासाय संविधानस्य महत्वातिशायिनी भूमिका प्रतिपादिता। अत्र दिवसे राष्ट्रपतिना पुस्तिका विमोचनं पणक प्रैष्य पत्रयोः विमोचनं डिजिटल प्रदर्शिन्याः उद्घाटनं चापि विहितम्। झारखण्डे भावि विधानसभायाः पञ्चमान्तिम चरणस्य निर्वाचनेभ्यः अधिसूचना अद्य प्रख्यापिता। निर्वाचनानाम् एतस्मिन् चरणे 6 जनपदेषु प्रतिष्ठापितेषु 16 विधानसभासनेषु मतदानं दिसम्बर 20 दिनांके समायोजयिष्यते। जम्मू कश्मीरे अद्यापराह्ने कश्मीर विश्वविद्यालयात् बहिः दुरापादिते विस्फोटाक्रमणे त्रयो नागरिकाः आहताः। दरगाह हजरतबल क्षेत्रे दुरापादितस्य अस्य आक्रमणस्यान्वीक्षणम् आरक्षिभिः विधीयते। इति वार्ताः।